संस्कृत ईपीजी पाठशालायां भवतां समेषां स्वागतम्। अहम् अद्य अत्र उपस्थितः राष्ट्रीयसंस्कृतसंस्थाने जयपुरे कार्यं करोमि। मम नाम अस्ति प्रोफेसर श्रियांशकुमार सिंघे। अद्य वयं सर्वदर्शनसंग्रहे आर्हद्दर्शनम् अधिकृत्य सप्ततत्त्वानां यद् उल्लेखः वर्तते तद्विषये पठामः। पाठ्यांशस्य नाम वर्तते सप्ततत्त्वानि। भवद्भिः पूर्वं श्रुतम् एव, मुक्तिमार्गे ये जीवाः आरूढाः भवन्ति तेषां जीवने सम्यक् दर्शनं, सम्यक् ज्ञानं, सम्यक् चारित्रं च आवश्यकं भवति। सम्यक् दर्शनं तत्त्वार्थ श्रद्धान स्वरूपकं प्रोक्तम् आस्ते। तत्र तत्त्वार्थ श्रद्धानं नाम तत्त्वानाम् अर्थ श्रद्धानं, तत्त्वार्थानां प्रयोजनेन सह श्रद्धानं। प्रयोजनं नाम किं? प्रयोजनं भवति सुखं स्यात् दुःखं न स्यात्। सर्वेपि जीवाः सुखं वाञ्छन्ति, दुःखं च त्यक्तुम् ईहन्ते। सर्वेपि जीवाः प्रयोजनेन एव वर्तन्ते। सर्वेषां प्रयोजनं दुःख विमुक्तिः, सुखावाप्तिः एव ज्ञायते। सुखं तावत् मिथ्या ज्ञानेन, मिथ्या श्रद्धानेन, मिथ्याचरणेन नैव भवितुमर्हति। अस्माकं संसारिणां यदाचरणम् आस्ते, यच्च ज्ञानं वर्तते लौकिकं शास्त्रीयं वा, तच्च ज्ञानं यदि आत्मज्ञानशून्यं स्यात् तर्हि तन्मिथ्या उच्यते। मिथ्याज्ञानेन यश्रद्धानं जायते तत्श्रद्धानं सम्यक् दर्शनं नास्ति। सम्यक् दर्शनत्वाभावे तत्र तत्त्वार्थानाम् अश्रद्धानम् एव कल्प्यते। तत्त्वानां श्रद्धानम् अर्थतया स्यात्, वास्तविकरूपेण स्यात्। जैनशास्त्रकारैः उक्तं यदि स्वस्मिन् आत्मनि जीवाजीवादीनि तत्त्वानि ज्ञेयानि स्युः तर्हि तत्त्वार्थश्रद्धानं भवति। यथा पूर्वोक्त पाठे उक्तं प्रणिधानविशेषाहित द्वैविध्यव्यापारजनितं तत्त्वार्थश्रद्धानं सम्यक् दर्शनम् इति। अत्र अस्मिन् पाठे सप्ततत्त्वानां किं स्वरूपम् आस्ते, जीवतत्त्वस्य अजीवतत्त्वस्य स्वरूपं जीवाजीवतत्त्वद्वयम् इति पाठे विस्तारतः विमर्शितं जातं। तथापि किञ्चिद् इव तत्र उद्ध्रियते। जीवतत्त्वं नाम किम् अस्ति? जीवतत्त्वं नाम जीवः नास्ति। जीवोऽहम्, अहं च मनुष्यः, अहं च कश्चन पदे स्थितः, अहं च शिक्षकः, अहं च चिकित्सकः इत्यादि रूपेण जीवतत्त्वं न ज्ञायते। मनुष्यः जीवः इत्यत्र जीवतत्त्वस्य अजीवतत्त्वस्य च परिज्ञानं भवति। अजीवतत्त्वं नाम शरीरं, जीवतत्त्वं नाम आत्मा। आत्मा च ज्ञानस्वरूपः। ज्ञानमेव तत्त्वं यदि अस्माभिः बुद्धौ प्रतिफलेत् तर्हि आत्मा जीवतत्त्वम्। आत्मनि रागादयः परिणामाः ये सन्ति ते जीवतत्त्वे नैव अन्तर्भूताः सन्ति। यतोहि रागादयः आश्रवतत्त्वे परिगणिताः विवेचिताः सन्ति। सप्ततत्त्वविवेचनेन एतत् सर्वं सरलतया ज्ञातुं
शक्नुमः। अतएव सप्ततत्त्वानि इति शीर्षकेण पाठः संयोजितः अस्ति। मुक्तिपुरुषार्थे सम्यक् दर्शनं तत्प्रादुर्भूतौ च बुद्धिसम्पन्नस्य जिज्ञासमानस्य वा शुभोपयोग-योगाभ्यां विशुद्धिम् आप्तवतः जीवस्य पुरुषस्य सप्ततत्त्वानां परिबोधः आवश्यकः प्रतीयते। तानि तत्त्वानि सन्ति जीवतत्वम्, अजीवतत्वम्, आश्रवतत्वम्, बन्धतत्वम्, संवरतत्वम्, निर्जरातत्वम्, मोक्षतत्वञ्च। इमानि खलु सप्ततत्त्वानि प्रयोजनभूततया ख्यापितानि सन्ति। प्रयोजनं तावत् प्रत्येकमपि जीवस्य भवति। मे सुखं स्यात्, दुःखं कदापि न स्यात्। सुखं लब्धुं दुःखञ्च विमोक्तुं प्रत्येकमपि जीवेन पुरुषार्थः विधातव्यः। स कदापि न सम्भवति एतेषां सप्ततत्त्वानां परिज्ञानेन विना। अतः सप्ततत्त्वानां महत्त्वम् अपि अस्माभिः परिबोध्यं। तत्र कश्चनपि लब्धबुद्धिपरिपाकः सङ्गी पञ्चेन्द्रियजीवः गुरुमुखात् द्रव्याणाञ्च उपदेशं श्रुत्वा बुद्धौ सन्धारयति एतानि सप्ततत्त्वानि। तत्र च स्वप्रभेदविज्ञानं विधाय परांश्च सर्वविधविकल्पान् त्यक्त्वा स्वात्मानम् एव गृह्णाति। तत् एव पुरुषार्थात् स सुखं लब्धुं दुःखञ्च परिहर्तुं शक्नोति। तत्र तावत् अनादितः कर्मबन्धनः संसारी जीवः मुक्तिपुरुषार्थं विहितवन्तश्च अर्हतः सिद्धांश्च जानाति सद्दधाति। यदा तदा तस्य मनसि मोक्षाभिलाषा जायते। मोक्षे एव वरं मह्यम् इति मोक्षतत्त्वं महदायते तन्मनसि। तत्एव तदुपायभूतः संवरनिर्जराख्ये तत्त्वे परिज्ञातुं स गुरोः सन्निधिं लभते। गुरूपदेशाच्च स स्वात्मानं जीवतत्त्वेन परिचिनोति। तद्व्यतिरिक्तञ्च सर्वं संयोगादिकम् अजीवतत्त्वम् इति जानीयात्। जीवे जायमानान् मोहयोगभवान् जीवपरिणामान् तन्निमित्ताच्च जीवप्रदेशेषु कर्मणाम् आगमनम् आश्रवः उच्यते। कर्मणाम् आगमनं भवति अर्थात् आश्रवः भवति इति तेन निश्चीयते। ततश्च सा आश्रवितकर्मणां बन्धोऽपि मे अस्तीति निश्चेतुं शक्नोति। कर्मणाम् आश्रवबन्धौ दुःखमूलौ तौ च परिहातव्यौ संवरनिर्जरार्थं स्वस्मिन् ज्ञानवैराग्योपार्जनार्थेन पुरुषार्थेण इति। जीवतत्त्वपरिज्ञानेन आश्रवबन्धव्यपगते सति संवरनिर्जरौ प्रवर्धेते। ततश्च यथाक्रमेण कर्मणां विमुक्ते सति मोक्षो जायते। एवं खलु सप्ततत्त्वानां परिज्ञानं जीवानां कृते तत्प्रयोजनवत्त्वं साधयति। एवं इमानि सप्ततत्त्वानि प्रयोजनभूतानि प्रज्ञप्तानि सन्ति। तस्मात् सप्ततत्त्वानि इति वर्णयन्ति केचन एवं भणति सर्वदर्शन संग्रहकारा। तेन तत्त्वार्थसूत्रस्य सूत्रमिदं प्रोक्तं जीवाजीवाश्रवबन्धसंबन्धनिजरा मोक्षाः तत्त्वानि एतेषां निरूपणं पाठ्यग्रन्थप्रमेयम् अनुसृत्य विधीयते। अत्र जीवतत्त्वं स्वकीयाः ज्ञानदर्शनादयः यत्र वर्तन्ते स स्वात्मा हि चेतनालक्षणत्वात् जीवतत्त्वम् अवधेयम्। सप्ततत्त्वेषु जीवतत्त्वमेव प्रामुख्यं भजते। अजीवतत्त्वं नाम जीवतत्त्वात् इतरत् सर्वम् अजीवतत्त्वं ज्ञेयं। चेतनालक्षणविपरीतत्वात् संसारी जीवः अनादितः कर्म नो कर्माद्य अजीवपदार्थैः सह संयुक्तो अस्ति। तेषां परिज्ञानं यद्भवति भवेच्च एतत् सर्वं जीवतत्त्वं निर्णेतव्यम्। जीवाजीवयोः यदि सृष्टि न स्यात्, जीवाजीवयोः यदि युगपत् मेलनं न स्यात्, तर्हि आश्रवतत्त्वं बन्धतत्त्वं भवितुं नार्हति। तत्र आश्रवतत्त्वं संसरणदशायां जीवेषु प्रतिक्षणं मोहकर्मोदये सति मोहरागद्वेषादयो भावाः मनोवाक्कायनिमित्तात् च अजीवप्रदेशेषु कंपनात्मकाः योगपरिणामाः जायन्ते। ततश्च शुभाशुभकर्मणाम् आगमनम् आत्मनि भवति। कर्मागम हेतुस्वरूपः आश्रवः
प्रोच्यते। सर्वदर्शन संग्रहकारः औदारिकादि कायादि चलन द्वारेण आत्मनः चलनं योगपद वेदनीयम् आश्रवः इति वदति। उदाहरति च स यथा सलिलावगाही द्वारं जलाद्याश्रव कारणत्वात् आश्रवः इति निगद्यते, तथा योग प्रणालिकया कर्माश्रवतीति स योगः आश्रवः। यथा आर्द्रं वस्त्रं समन्तात् वातानीतं रेणुजातम् उपादत्ते, तथा कषाय जलाद्रः आत्मा योगानीतं कर्म सर्वप्रदेशैः गृह्णाति। यथा वा निस्तप्तायः पिण्डः जले क्षिप्तोऽम्भः समन्तात् गृह्णाति, तथा कषायोष्णो जीवो योगानीतं कर्म समन्तात् आदत्ते। कायवाङ्मनः कर्मयोगः स आश्रवः च इति सूत्रद्वयं बुद्धौ निधाय आश्रवतत्त्वं समालोचितम् इह। संसारिणो हि सर्वे जीवाः औदारिक वैक्रियक आहारक तैजस कार्मणादि शरीरेभ्यः विग्रहगतौ द्वाभ्यां भवावाप्तौ च त्रयैः शरीरैः संयुक्ताः भवन्ति। तदनुसारेणैव तेषां जीवन व्यवहाराः प्रचलन्ति। ततश्च कर्मबंध प्रणालिकया जीव प्रदेशेषु कंपन स्वरूपो योग परिणामः आश्रव भावः ग्राह्यः तत्व निरूपणया इति कृत्वा च सा कर्मबंधन हेतोः दुःखमयो दुःख हेतुश्च ज्ञायताम्। आश्रवः सर्वथा दुःखमयः दुःख हेतुश्च प्ररूपितः जैनागमे। दुःख हेतुत्वात् एव च सा आश्रवः हेयः। मुक्ति पुरुषार्थे तस्य हानं यथाक्रमं भूत्वा मुक्तिलाभो भवतीति स्पष्टम्। आश्रव तत्त्वम् अवबोधयितुं ग्रन्थकारेण उदाहरणत्रयं दत्तं। तेषाम् अत्र अवबोधः कार्यते। तत्र प्रथमः यथा खलु जलयानं किमपि सागरे तरति, तस्मिन् जलयाने छिद्रं छिद्राणि वा स्युः चेत् जलागमो भवत्येव। ततश्च जलयानं सागरे निमज्जत्येव। जलयाने जलागम द्वाराणीव जीवे कर्मागम द्वाराणि ज्ञातव्यानि। कर्मागम द्वारम् आश्रव तत्त्वं ज्ञेयम्। यथा जलादिभिः आर्द्रभूतानि तैलादिभिश्च स्निग्धानि वस्त्राणि समन्तात् वा वायुभिः निकटे नीतं रेणुजातं वस्त्राणि श्लिष्यति, तथैव मोहरागादिभिः आर्द्रा आत्मा योग परिणामैः जीवं प्रत्याकृष्ट कार्माणवर्गणा जनितानि कर्माणि श्लिष्यन्ति बध्नन्ति वा। एवं तत्र स्निग्ध कारणभूतं मोहादिराग परिणामः आश्रवः उच्यते इति द्वितीयो दृष्टान्तः। अथ तृतीयः दृष्टान्तः यथा च नितरां तप्तः उष्णभावेन वा परिणतः अयः पिण्डः जलराशौ क्षिप्तः भवति, स च पिण्डः जलराशौ क्षिप्तः सन् समन्तात् जलं गृह्णाति। तथैव खलु आत्मापि कषाय भावाविष्टो भवति, अज्ञानजन्य रागानलोष्णो वा भवति, ततः योगानीतं कर्म समन्तात् आददते इति आश्रव तत्त्वम् अवबुध्यते। अत्र कषायम् अधिकृत्य ग्रन्थकारो लिखति कसति हिनस्ति आत्मानं कुगति प्रापणात् इति कषायः क्रोधो मानो माया लोभश्च इति। शास्त्रदिशा कषायः षोडशविधः प्रज्ञाप्यते। अनन्तानुबन्धी क्रोधः, अनन्तानुबन्धी मानः, अनन्तानुबन्धी माया, अनन्तानुबन्धी लोभः इति अनन्तानुबन्धी कषाय चतुष्कम्। एवमेव अप्रत्यक्षानावरणकषायस्य प्रत्यक्षानावरणकषायस्य संज्वलनकषायस्य चापि चतुष्कं योजनीयं। कर्मणाम् आश्रवणे खलु एतेषां कषायपरिणामानां महती भूमिका कर्मसिद्धान्तानुगुणेन ज्ञातव्या भवति। पुनश्च सर्वदर्शनसंग्रहे ग्रन्थकारः आश्रवभेदान् निरूपयति। सः वदति आश्रवः द्विविधः शुभाशुभभेदात्। अत्र अहिंसादिः शुभकाययोगः, सत्यमितहितभाषणादि शुभो वागयोगः, अर्हत सिद्धाचार्योपाध्याय साधु नामधेय पंच परमेष्टि भक्ति तपोरुचि श्रुतविनयादिः शुभो मनोयोगः। एतद् विपरीतस्तु अशुभः त्रिविधो योगः ज्ञातव्यः। तदेतत् आश्रवभेद प्रभेदजातं कायवाङ् मनः कर्मयोगः स आश्रवः शुभः पुण्यस्य अशुभः पापस्य इत्यादि सूत्र संदर्भेण स समरंभम अभाणि। अत्र
पूज्यपाद देवनंदिना विषयो अयम सुस्पष्टीकृतः सः स्पष्टं वदति। निमित्तापेक्षया आत्मपरिस्पन्दः काययोगः निमित्तापेक्षकः वाक्परिणामाभिमुखस्य आत्मनः प्रदेशपरिस्पन्दः भागयोगः एवमेव च बाह्यं निमित्तमनोवर्गणालम्बने च सति मनः परिणामाभिमुखस्य आत्मप्रदेशपरिस्पन्दः मनोयोगः अपि च अर्हतां वा सयोगकेवलिनां कर्मणां घातिकर्मणां क्षयेऽपि त्रिविधवर्गणापेक्षः आत्मप्रदेशपरिस्पन्दः योगः वेदितव्यः। एवं ज्ञायतां शुभाशुभप्रवृत्तेः कायवाङ् मनोयोगानां द्वौ भेदौ ज्ञातव्यौ स्तः। तत्र शुभकाययोगस्तु अहिंसादिरूपेण कायप्रवृत्ति, अशुभश्च काययोगः प्राणातिपातादत्तादान मैथुनादिकर्मसु प्रवृत्तिः, शुभवागयोगः सत्यहितमितभाषणादिषु प्रवृत्तिः, अशुभवागयोगस्तावत् अनृतभाषणपरुषा सभ्यवचनादिषु प्रवृत्तिः। अर्हतसिद्धाचार्योपाध्याय साधु पंचपरमेष्ठिनां श्रुतोपदेश भक्ति तपोरुचि प्रभृति कार्याणां विषये मनसा चिंतनं शुभो मनोयोगः। बद्धबंधन मिथ्या प्रलाप चौर्यकर्म मैथुनादि व्यवहारेषु परिग्रहादि मूर्छा परिणामेषु च मनसा चिंतनम् अशुभ मनोयोगः। अत्र तीव्र मंद भावापेक्षया ज्ञाताज्ञात भावापेक्षया अधिकरणापेक्षया वीर्य विशेषापेक्षया च आश्रवस्य विशेषो ज्ञातव्यो भवति। ततश्च जीवाधिकरणगम्यः आश्रवः अष्टोत्तरैकशतविकल्पको भवति। तद्यथा अधिकरणं त्रयं समरम्भः समारम्भः आरम्भश्च योगश्च त्रयः काययोगः वचो योगः मनोयोगश्च व्यापारः त्रयः कृतः कारितः अनुमतश्च कषायो वै चत्वारः क्रोधः मानो माया लोभश्च। अत्र समरम्भः प्रोच्यते प्रयत्नावेशः योजना निर्धारणादि, समारंभस्तु साधन समभ्यासीकरणम्, आरंभस्तु कार्यप्रक्रमः इति। अपि च अजीवाधिकरणापेक्षयापि बहवः आश्रवभेदाः शास्त्रकारैः विवेचिताः। इदानीं कर्म प्रकृतीनाम् आश्रवणे खलु जीवस्य ये भावाः परिणामाः प्रवृत्तयश्च भवन्ति तदपेक्षया आश्रवभेदाः प्रज्ञापनीयाः भवन्ति। तत्र अस्माभिः बुद्धि नियोज्या स्यात्। अत्र शास्त्रकारः वदति जीवाः खलु स्पर्शनादीन्द्रियैः स्पर्शादि विषयेषु प्रवर्तन्ते, तेषां ज्ञानम् इन्द्रियद्वारेण एव तत्तद् विषयं स्पृशत् ज्ञातुम् अशक्नोति, तस्मात् इन्द्रियप्रवृत्तिः आश्रवः प्रोच्यताम्। तद्यथा अपरे तु एवं मे निरे आश्रवयति पुरुषं विषयेषु इन्द्रियप्रवृत्तिः आश्रवः। इन्द्रियद्वारा हि पौरुषं ज्योतिः विषयान् स्पृशत् रूपादि ज्ञान रूपेण परिणमति। अत्र ज्ञायते इंद्रिय द्वारा यदि ज्ञान प्रवृत्तिः भवति तदा ज्ञानं मोह राग द्वेष भावान् उत्पादयति, अथवा आत्मनि मोह राग द्वेषादयः जायन्ते। ते मोह राग द्वेषादयः इंद्रिय व्यापार हेतोः भवन्ति आश्रवाः। अतः इंद्रिय प्रवृत्तिरपि आश्रव रूपेण अत्र विवेचिता। अपि च बन्धतत्वं जैन परंपरायाम् आत्मकर्मणोः अन्योन्य प्रदेशानुप्रवेशात्मको बन्धः बन्ध एव बन्धः तत्त्वेन ज्ञातत्वात् बन्धतत्वमिति निर्णेतव्यम्। अत्र सर्वदर्शन संग्रहकारः वदति मिथ्यादर्शनावृत्ति प्रमादकषायवशात् योगवशाच्चात्मा सूक्ष्मैक क्षेत्रावगाहिनाम् अनंतानंत प्रदेशानां पुद्गलानां कर्मबंध योग्यानां आदानम् उपश्लेषणं यत् करोति स बन्धः तदुक्तं सकषायत्वात् जीवः कर्मणो योग्यान् पुद्गलान् आदत्ते स बन्धः इति सूत्रकारस्य वचनं वर्तते। अत्र सुस्पष्टं प्रतिभाति आत्मा खलु मिथ्यादर्शनेन अविरति परिणामेन प्रमादेन कषाय परिणामेन च आविष्टो वशीभूतो वा सन् मनोवचो काय योगैश्च वशीकृतः तिष्ठति। यदा तदा तस्य यद्भवति सूक्ष्मैक क्षेत्रावगाहितया विविध कर्मणाम् अनंत प्रदेशानां पुद्गलानां ग्रहणं
उपश्लेषणम् आत्मप्रदेशेषु तदुच्यते बन्धः। बन्धहेतवः बन्धलक्षणप्रज्ञापनेन सह निर्दिष्टाः अत्र सन्ति। कर्मबन्धस्य भेदाः अपि वर्तन्ते। कर्मबन्धस्य हेतवः मिथ्यादर्शनम्, अविरतिः, प्रमादः, कषायः, योगः विमर्शितः अस्माभिः। किञ्चित् एव तेषां वैशिष्ट्येन विवेचनम् अपि ज्ञातव्यं भवति। मिथ्यादर्शनम् अत्र परोपदेशानपेक्षं तत्त्वाश्रद्धानं नैसर्गिकं प्रोक्तं। तच्च तत्त्वेषु अश्रद्धानं यदि परोपदेशेन जायते तर्हि परोपदेशजं प्रज्ञप्तं। गृहीतमिथ्यात्वम् अगृहीतमिथ्यात्वञ्च इति शास्त्रेषु प्रतिपादितं वर्तते। आत्मज्ञानारुचिस्वरूपः तत्त्वार्थाश्रद्धानं सर्वमिथ्यादृष्टिषु साधारणत्वात् अगृहीतमिथ्यात्वम् उच्यते। अगृहीतमिथ्यात्वसत्त्वे च परोपदेशादिशिक्षया ज्ञायते यत् विपरीतश्रद्धानुमूलकं मिथ्यादर्शनम्। सद्देव गुरुधर्मविषये तदुच्यते गृहीतमिथ्यात्वमिति। अविरतिपरिणामस्तु पापविरतेः अभावात् इन्द्रियविषयेषु प्रशस्थावरेषु संयमाभावत्वं प्रवर्तनत्वं द्योतयति। प्रमादस्तु पञ्चदश विधौ भवति। तत्र चत्वारो भेदाः कषायस्य, विकथायाः चत्वारः भेदाः, इन्द्रियप्रवृत्तेः पञ्चभेदाः, प्रणयः, निद्रा च सर्वे मिलित्वा पञ्चदश प्रमादभेदाः शास्त्रकारैः सूचिताः। पंचसमितिषु त्रिगुप्तिषु च अनुत्साहस्वरूपः यः परिणामः भवति स प्रमादः बन्धहेतुषु प्रमुखायते। साम्प्रतं बन्धभेदाः चत्वारः प्रज्ञप्ताः। जीवकर्मणोः मिथो बन्धः बहुविधेन शास्त्रेषु प्रज्ञप्ता। अत्र प्रमुखतया ये चत्वारः भेदाः सन्ति ते वर्तन्ते प्रकृतिबन्धः, स्थितिबन्धः, अनुभागबन्धः, प्रदेशबन्धश्च। अत्र सर्वदर्शन संग्रहकारः खलु एतेषां विवेचनं किञ्चिद् इव प्रस्तौति। बन्धः चतुर्विधः इत्युक्तं प्रकृतिस्थिति अनुभवप्रदेशाः तद्विधयः इति। तत्र प्रकृतिबन्धः बहुषु शास्त्रेषु विपुलतया विविच्यते शास्त्रकारैः। अत्र तु केवलम् अष्टविधानां कर्मणां प्रकृतिं संसूच्य विवेचनं विधीयते। ज्ञानावरणाद्यष्टविधकर्मणां प्रकृति उच्यते। इदानीं ज्ञानावरणस्य प्रकृतिः अर्थानवगमः, दर्शनावरणस्य अर्थानालोकनं, सद् असद्वेदनीयस्य प्रकृतिः सुखदुःखसंवेदनं, दर्शनमोहस्य प्रकृतिः तत्त्वार्थस्य अश्रद्धानं, चारित्रमोहस्य प्रकृतिः असंयमः, आयुषः कर्मणः प्रकृतिः भवधारणं, नाम्नः कर्मणः प्रकृतिः नरनारकादि नामकरणं, गोत्रस्य प्रकृतिः उच्चैः नीचैः अवस्थानम्, अन्तरायस्य च प्रकृतिः दानादिषु विघ्नकरणम्। एतादृशीं प्रकृतिम् अनुकृत्य यदा कर्मत्वेन परिणताः पुद्गलाः जीवेन सह बन्धभावम् आप्नुवन्ति तदा ते कर्मपुद्गलाः ज्ञानावरणादिसंज्ञया परिणमन्तः तत्तत् योग्यपुद्गलद्रव्यस्य आकारवन्तः भवन्ति। इत्येवं विधो बन्धः प्रकृतिबन्धः ज्ञेयः। अपि च स्थितिबन्धः ज्ञानावरणादिकर्मणां जीवेन सह बन्धनानन्तरं यावत् कालं जीवे अवस्थानं भवति तावत् तत् स्थितिबन्धः प्रोच्यते कर्मणां। पूज्यपाददेवनन्दिस्तु अत्राह तत्स्वभावात् अप्रच्युतिः स्थितिः। यथा अजागो महिष्यादि क्षीराणां माधुर्यस्वभावात् अप्रच्युतिः स्थितिः, तथा ज्ञानावरणादीनाम् अर्थावगमादि स्वभावात् अप्रच्युतिः स्थितिः। स्थितिबन्धं विवृणन् श्रीमाधवाचार्यः अपि एवमेव भाषितवान्। तेन अन्तरायस्य आदितः तिस्रीणां ज्ञानावरणस्य, दर्शनावरणस्य, वेदनीयस्य च कर्मणाम् उत्कृष्ट स्थितिबन्धः सूचिता 30 सागरोपं कोटिकोट्यः। अष्टविध कर्मणां मूलप्रकृतीनाम् उत्कृष्ट स्थितिबन्धः जघन्यबन्धश्च उत्तरप्रकृतीनां शास्त्रेषु विव्रियते शास्त्रकारैः ततः ज्ञायताम्। इदानीम् अनुभागबन्धः ज्ञानावरणादीनां कर्मप्रकृतीनां जीवेन सह बन्धे सति तासु कर्मप्रकृतिषु यथा योग्यतया हि काचित् फलदानशक्तिरपि जायते। सा च शक्तिः बन्धकार्ये हि
जीवकृत मोहरागादि प्रभावात् निष्पद्यते। पुनश्च उदय काले जीवस्य पारतन्त्र्यानुभवे संसरणे च निमित्तभूतः भवति इत्येवं विधः अनुभागबन्धः ज्ञायताम्। विपाको अनुभवः इत्यनेन तथा च तदरसविशेषोऽनुभवः यथा अजागो महिष्यादि क्षीराणां तीव्रमन्दादिभावेन रसविशेषः तथा कर्मपुद्गलानां स्वगतसामर्थ्यविशेषोऽनुभवः ज्ञायते। अनुभवः एव अनुभागः, अनुभागबन्धः अनुभागेन फलदान सामर्थ्येन सूच्यते। प्रदेशबन्धः योग विशेषात् निमित्तात् कार्माणवर्गणायाः परमाणवः कर्मत्वेन परिणमन्तः हि यदा जीव प्रदेशेषु एक क्षेत्रावगाह्यतया संस्थिता भवन्ति तदा हि तन्नाम प्रदेशबन्धः इति उक्तञ्च तत्त्वार्थसूत्रे। नाम प्रत्ययाः सर्वतो योग विशेषात् सूक्ष्मैक क्षेत्रावगाः स्थिताः सर्वात्म प्रदेशेषु अनन्तानन्त प्रदेशाः इति सर्वदर्शन संग्रहेपि ग्रंथकृता प्ररूपितम्। कर्म भाव परिणत पुद्गल स्कंधानाम अनंतानंत प्रदेशानाम आत्म प्रदेशानुप्रवेशः प्रदेशबन्धः इति। इदानीं संवर तत्त्वम्। आश्रव निरोध लक्षणः संवरः। संवृणोतीति संवरः यतश्च उपयोगः संव्रियते स्वात्मनि तत एव जायते खलु आश्रवाणां निरोधः इति संवृणोति इति संवरः इति निरुक्तिः सम्यक् प्रतिभाति। सर्वदर्शन संग्रहकारः तत्त्वार्थ सूत्रम् अनुसृत्य भाष्यते आश्रव निरोधः संवरः सगुप्ति समिति धर्मानुप्रेक्षा परिसय चारित्रैः इति। येनात्मनि प्रविशत कर्म प्रतिसिध्यते सा गुप्ति समित्यादि संवरः संचार कारण योगात् आत्मनो गोपनम गुप्तिः सा त्रिविधा कायवांग मनो निग्रह भेदात् प्राणी पीड़ा परिहारेण सम्यक ऐनं समिति। ईर्याभासादि भी पंचधा भवति प्रपंचितञ्च हेमचंद्राचार्यैः केषुचित् श्लोकेषु। लोकातिवाहिते मार्गे चुम्बिते भास्वदंशुभिः जन्तुरक्षार्थमालोक्य गतिरीर्यामता सताम् अनवद्यमृतं सार्वजनीनं मितभाषणं प्रियावाचं यमानां सा भाषा समितिरुच्यते। द्विचत्वारिंशताभिक्षा दोषैः नित्यमदूषितं मुनिर्यदन्नमादत्ते सैषणा समितिर्मता आसनादीनि संवीक्ष्य प्रतिलङ्घ्य च यत्नता गृहिणीयान्निक्षिपेत ध्यायेत् सादान समिति स्मृता कफ मल मूत्र प्रायैः निर्जन्तु जगतीतले यत्नात् यद उत्सृजेत् साधु सोत्सर्ग समितिर्भवेत्। एतेषां पंच समितीनां ईर्या समिति भाषा समिति ऐषणा समिति आदान निक्षेपण समिति उत्सर्ग समितिश्च प्रमादम् अपहर्तुं स्वीक्रियते साधुचर्यायाम्। एतेषां विवेचनम् अत्र द्रष्टव्यम् आस्ते। इदानीं निर्जरा तत्त्वम्। मुक्ति मार्गे भवति साधकानाम् एक देश कर्म संचय लक्षणा निर्जरा स्वरूपाचरण विवृद्ध्या निजात्मनि शुद्धेर वृद्धि ततश्च अशुद्धेः अंशतः क्षरणं यत्र भवति सा भाव निर्जरा मुक्तेः कारणं प्रज्ञप्ता। तत्सत्त्वे द्रव्यकर्मणाम् अंशतया क्षरणं द्रव्य निर्जरया समवधेया। साम्प्रतं सर्वदर्शन संग्रह वचोनुसारेण निर्जरा तत्त्वं ज्ञायताम्। अर्जितस्य कर्मणः तपः प्रभृतिभिः निर्जरणं निर्जराख्यं तत्त्वं चिरकाल प्रवृत्त कषाय कलापं पुण्यं सुख दुःखे च देहेन जरयति नाशयति। तत्र केशोल्लुञ्चनादिकं तपः उच्यते। सा निर्जरा दुविधा यथा कालौपक्रमिक भेदात् तत्र प्रथमा यस्मिन् काले यत् कर्म फलप्रदत्वेन अभिमतं तस्मिन्नेव काले फलदानात् भवन्ति निर्जरा कामादि पाकजा इति च जे गीयते। यत् कर्म तपोबलात् स्वकामनया उदयावलिं प्रवेश्य प्रपद्यते सौपक्रमिक निर्जरा। संसार बीज भूतानां कर्मणां जरणादय निर्जरा सम्मता द्वेधा सकामा काम निर्जरा अपि च स्मृता सकामा यमिनाम् अकामा तु अन्यदेहिनाम् इति
स्पष्टं निर्जरातत्वम् मोक्षतत्त्वञ्च कृष्णकर्म विप्रमोक्षो मोक्षः इति सुप्रसिद्धं वचः सर्वैः अंगीक्रियते पूज्यपाद देवनन्दिस्तु मोक्षं भासते एवं निरवशेष निराकृत कर्मवलकलङ्कस्य अशरीरस्य आत्मनः अचिन्त स्वाभाविक ज्ञानादिगुणम् अव्यावाद सुखम् आत्यान्तिकम् अवस्थान्तरं मोक्षः इति अत्र सुस्पष्टम् एतत् विकार स्वरूपायाः अशुद्धतायाः विगलनेन स्वात्मनि नैर्मल्य समुद्भवः भावमोक्षः ततश्च समेषामेव कर्मणां सर्वतोभावेन अभावः द्रव्य मोक्षः इति एवं सर्वदर्शन संग्रहे अपि उच्यते मोक्ष विषयकम् मिथ्यादर्शनादीनां बंध हेतूनां निरोधे अभिनव कर्माभावात् निर्जरा हेतु सन्निधानेन अर्जितस्य कर्मणः निरसनात् आत्यांतिक कर्म मोक्षणं मोक्षः मोक्षम् अवाप्य जीवाः लोकाग्रे गच्छति अयोग केवलिनः ये सन्ति योग निरोधात् देहादिकं त्यक्त्वा ऊर्ध्वगमनं कुर्वन्ति ते सिद्धाः भवन्ति तच्च कर्माभावे कथं संभवति इत्यपि यत्र विचारः विहितः वर्तते यथा अष्टदण्डादि भ्रमिपेरितं कुलालचक्रम् उपरमतेपि तस्मिंश्च तद्बलात् एव असंस्कारक्षये भ्रमति तथा भवस्थेन आत्मना अपवर्गप्राप्तये बहुशो यत्कृतं प्रणिधानं मुक्तस्य तदभावेपि पूर्वसंस्कारात् आलोकान्तं गमनम् उपपद्यते यथा वा मृत्तिकालेपकृत गौरवम् अलाभु द्रव्यं जले अधः पतति पुनः अपेत मृत्तिका बन्धम् ऊर्ध्वं गच्छति आलाभु द्रव्यं तथैव कर्मरहितः आत्मा असंगतत्वात् ऊर्ध्वं गच्छतु बन्धच्छेदात् एरण्यबीजवत् च ऊर्ध्वं गतिस्वभावात् चाग्निशिखावच्च इति अत्र उक्तवान् अन्योन्यं प्रदेशानुप्रवेशे सति अविभागेन अवस्थानं बन्धः परस्पर प्राप्तिमात्रं संगः तदुक्तं पूर्वप्रयोगात् असंगतत्वात् बन्धच्छेदात् तथागति परिणामाच्च आविद्ध कुलाल चक्रवत् व्यपगत लेपालाभुवत् ऐरण्यबीजवत् अग्निशिखावच्च इति सः लिखितवान् अत्र सप्ततत्व प्ररूपणेन सह नवतत्वानि अपि सन्ति इति प्रसंगः अपि ग्रन्थकारेण उपस्थापितः पुण्यतत्वं पापतत्वञ्च एतैः सप्ततत्वैः सह संयुज्य नवतत्वानि भवन्ति अत्र नवतत्वानि नोक्तानि सप्ततत्वानि विमर्शितानि तत्र आश्रव तत्वे बंध तत्वे पुण्यपापयोः अंतर्भावः भवति अतः सप्ततत्व प्ररूपणा सप्ततत्व विवेचनेन समाप्ता भवति। धन्यवादः।